योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः रसिकाः भावुकाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन अद्य पुनरेकवारं फाल्गुनमासे कृष्णपक्षे एकादश्यां भौमवासरे एतदनुसारं मार्च मासस्य 25तमे दिनाङ्के 25 उत्तर 2000तमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिरवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं वयं मङ्गलाचरणपूर्वकं सद्ग्रन्थं सेवयामः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। ध्यान साधना जीव ब्रह्मणोः ऐक्यम् इति विषये अस्माकं संवादः चलति, स्वाध्यायः चलति। अत्र एतस्य प्रकरणस्य यः द्वितीयः श्लोकः अस्ति, यत्परं सकलवागगोचरं गोचरं विमलबोधचक्षुषः शुद्धचिद्घनमनादिवस्तु यत् ब्रह्मतत्त्वमसि भावयात्मनि। एतस्य श्लोकस्य चर्चा चलति। अत्र रथोद्धता इति वृत्तम् अर्थात् छन्दः वर्तते। यस्य विषयस्य चर्चा चलति तस्य विषयस्य निरूपणं भगवत्पादैः रथोद्धता वृत्ते कृतमस्ति। तर्हि एतस्य विषयस्य एतस्य श्लोकस्य तात्पर्यमस्ति यत् परमात्मा वा आत्मतत्त्वं वाण्याः विषयः नास्ति। भवतु कलात्मिका वाणी अस्ति अर्थात् वाक्कौशलमस्ति, सकलवाग् अगोचरम्। आत्मतत्त्वं ब्रह्मतत्त्वं वाण्या ज्ञातुं न शक्यते। एवं च वाण्याः यावन्तः प्रकाराः सन्ति तेषु प्रकारेषु अपि आत्मतत्त्वं ज्ञातुं न शक्यते। परा पश्यन्ति मध्यमा वैखरी इति चतस्रः वाण्यः सन्ति। एतासां वाणीनां
अपि बोधः भवति सम्यक् प्रकारेण कदा तर्हि श्रीमद्भगवद्गीतायाः यदेकं लघुपुस्तकमस्ति तत्र एवं च भवद्भिरपि अन्यत्र अयं श्लोकः श्रुतपूर्व एव स्यात्। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तुन्वन्ति देवैः सदा वेदैः साङ्गपदक्रमोपनिषदिर्गायन्ति यं सामगा ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। अयं प्रसिद्धः श्लोकः अस्ति। एतस्मिन् श्लोके एव चतस्रः वाण्यः निरूपिताः सन्ति। अत्र भगवत्पादाः इदमेव स्पष्टं कुर्वन्ति यत् आत्मतत्त्वं ब्रह्मतत्त्वं वाण्याः विषयः नास्ति, मनसः अपि विषयः नास्ति। तर्हि कदाचित् प्रश्नः भवति, यदि वाण्याः विषयः नास्ति चेत् एतस्मिन् विषये किमर्थम् एतावन्तः श्लोकाः सन्ति, एतावन्तः ग्रन्थाः सन्ति, एतावन्ती व्याख्यानानि सन्ति, किमर्थम्? तर्हि पूर्वभूमिकारूपेण तद् निरूपणं भवति। यथा अस्माभिः कुत्रचित् गन्तव्यमस्ति चेत् साधनस्य आवश्यकता भवति, किन्तु गन्तव्यस्थानं यदि प्राप्यते पश्चात् साधनं बहिः एव स्थापनीयं भवति, अन्तस्तु अस्माभिरेव गन्तव्यं भवति। तद्वत् तटं यावत् प्रापयति इयं वाणी, तदनन्तरं तु अस्माभिरेव यात्रा कर्तव्या भवति। अर्थात् वाण्याः चत्वारि रूपाणि सन्ति इति सर्वेपि वदन्ति, किन्तु मूलतः चत्वारि रूपाणि न सन्ति, पञ्चरूपाणि सन्ति। तर्हि प्रश्नः भवति, परावाणी अस्ति, पश्यन्ती वाणी अस्ति, मध्यमवाणी अस्ति, वैखरी वाणी अस्ति। तर्हि प्रश्नः भवति, पञ्चमा का? तूष्णीं, मौनं। यदि वाण्याः महत्त्वं न स्यात् चेत् परमात्मना भगवद्गीतायाम् उक्तं न स्यात् वादः प्रवदतामहम्। किन्तु तेनैव परमात्मना पुनः भगवद्गीतायाम् उक्तं मौनं चैवास्मि गुह्यानाम्। तर्हि मौनं चैवास्मि गुह्यानाम् अत्र एतस्य तात्पर्यम् आगच्छति। यदि गुह्यं ज्ञानम्, अत्र गुह्यानां नाम गुह्यं ज्ञानं नाम आत्मज्ञानं, ब्रह्मज्ञानं। तर्हि यैः महानुभावैः गुह्यं ज्ञानं प्राप्तमस्ति वा अनुभवः कृतः अस्ति, पश्चात् ते मौनिनः भवन्ति। पश्चात् वाण्याः आवश्यकता न भवति। कः शब्दः कस्मिन् लिङ्गे चलति, पश्चात् आवश्यकता न भवति। यथा बालकः बाल्यावस्थायां चलितुम् इच्छति, तस्मिन् समये साधनस्य आवश्यकता भवति। किमपि गृहीत्वा संगृह्य आधारं नीत्वा सः चलति, किन्तु यदा सः चलितुं जानाति पश्चात् तस्य साधनस्य आवश्यकता नास्ति। तद्वदत्रापि उक्तं वर्तते यत् वाणी ब्रह्मतत्त्वस्य आत्मतत्त्वस्य ज्ञानाय नावश्यकी, वाणी नावश्यकी। अत्र जिह्वा आवश्यकी नास्ति इति उक्तं। कारणं जिह्वायाः कार्यद्वयं वर्तते। एकं कार्यमस्ति वादः, द्वितीयं कार्यमस्ति स्वादः। अर्थात् ऋषयः मुनयः पुराकाले वनेषु उपवनेषु स्थित्वा ध्यानपदवीं प्राप्तवन्तः। भोजने अपि तेषाम् अंकुशः आसीत्, एवं च भाषणे अपि तेषाम् अंकुशः आसीत्। अतः अत्र सकलवाक् अगोचरम्। अत्र वाक् इति
सकलशब्देन अयमपि एकः अर्थः भवति यद् जिह्वायाः यावन्ति कार्याणि सन्ति तेषां सर्वेषामपि कार्याणाम् अत्र व्यतिरेकः, अर्थात् जिह्वा सहायकी नास्ति आत्मतत्त्वं ज्ञातुं। कारणं यदि अस्माभिः स्वादग्रहणं क्रियते चेदपि मधुरः स्वादः अस्ति, आम्लः अस्ति, कटुः अस्ति, तिक्तः अस्ति, यत्किमपि स्वादग्रहणे अपि बुद्धिः आवश्यकी अस्ति। यदि बुद्धिः अस्ति चेत् ज्ञातुं शक्यते यद् एतस्य पदार्थस्य स्वादः एतादृशः अस्ति। एवं च किमपि भाषणं कर्तव्यमस्ति, व्याख्यानं दातव्यमस्ति चेदपि तत्र शब्दानां सङ्कलनं कृत्वा सर्वं स्थापनीयं भवति इति कृत्वा तत्रापि बुद्ध्याः आवश्यकता भवति। एवमेव कश्चिद् वदति चेत् सः झल्पति इति वक्तुं शक्यते, वदति इति वक्तुं न शक्यते। तर्हि सकलवाक् अत्र सकलशब्देन अयमपि एकः अर्थः ग्राह्यः, अयमेकः अर्थः। यत् जिह्वायाः आवश्यकता नास्ति। यथा जिह्वा शान्ता भवति, मौनं प्राप्नोति, भोजनाद् विरक्ता भवति, स्वादात् विमुखा भवति, तदा यस्य विषयस्य चर्चा क्रियते तस्मिन् विषये अस्माकं काचित् प्रवृत्तिः भवति। किन्तु अग्रे उक्तं विमलबोधचक्षुषः, अत्र नेत्रयोः आवश्यकता वर्तते, किन्तु विमलबोधचक्षु अर्थात् निर्मलज्ञानयुक्ता दृष्टिः। केचन महानुभावाः तादृशाः भवन्ति येषां दर्शनमात्रेण तेषां नेत्रयोः महती करुणा भवति। ते केवलं भावपूर्वकं पश्यन्ति चेदपि बोधः कदाचित् भवति। दृष्टिदानम् इति कृत्वा अस्माकम् अध्यात्मपरम्परायाम् एका दीक्षा अस्ति, दृष्टिदीक्षा। वाण्या वक्तुं न शक्यते, अपि तु कदाचित् दृष्ट्या अपि दातुं शक्यते। तर्हि दृष्टिः भवतु, किन्तु विमला दृष्टिः, विमला दृष्टिः, निर्मला दृष्टिः, ज्ञानपूर्णा दृष्टिः। अत एव कदाचित् अध्यात्मपरम्परायाम् अस्माभिः अवलोकितमस्ति, पुनश्च अनुभूतमस्ति। कदाचित् गुरवः न वदन्ति, किन्तु प्रेमपूर्वकं भावपूर्वकं ज्ञानपूर्णं केवलं दृष्टिदानं कुर्वन्ति चेदपि बोधः भवति। वृक्षं वटतरोर्मूले वृद्धा शिष्या गुरोर्युवा गुरोस्तु मौनं व्याख्यानं, मौनं व्याख्यानं। तर्हि अत्र मौनं व्याख्यानम् इति शब्दप्रयोगेण ज्ञातुं शक्यते यद् मौनेनापि व्याख्यानं दातुं शक्यते। व्याख्याने वाण्याः आवश्यकता भवति, अर्थात् मौनमपि एका वाणी। गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशयाः। तस्य मौनव्याख्यानस्य फलश्रुतिः का? तर्हि शिष्याः छिन्न संशयाः। शिष्याणां हृदि संशयाः न सन्ति, संशयरहिताः भवन्ति। कदा? मौनपूर्वकं व्याख्यानं दीयते। किन्तु यदा मौनपूर्वकं व्याख्यानं भवति वा मौनेन व्याख्यानं भवति तस्मिन् समये गुरोः करुणापूर्णा दृष्टिः अपि तत्र कारणरूपा भवति। केवलं दृष्ट्वा पश्यन्, गुरुः पश्यन् पाठयति। अत्र तादृशमेकं वाक्यम्, उट्टङ्कनीयमिदं वाक्यं। गुरुः पश्यन् पाठयति। दृष्टिदीक्षा वर्तते, तद्वदेका स्पर्शदीक्षा अपि अस्ति। स्पर्शस्य अनुभवः अपि वाण्या प्रतिपादयितुं न शक्यते। अर्थात् शब्दाः विरामं प्राप्नुवन्ति। करुणापूर्णायाः दृष्ट्याः यदा अनुभवः भवति, भावपूर्णस्य स्पर्शस्य यदा अनुभवः भवति, तदा शब्दाः अपि शान्ताः भवन्ति। शब्दैः तद् अभिव्यक्तुं न शक्यते, प्रतिपादयितुं न शक्यते, निरूपयितुं न शक्यते। तादृशी इयम् एका अवस्था वर्तते। चिन्तनदीक्षा अपि अस्ति। केवलं चिन्तनं कृत्वा
गुरुः अन्यत्र स्थितः भवति, शिष्यः अन्यत्र स्थितः भवति, किन्तु गुरुः चिन्तनपूर्वकं यद् एतद् ज्ञानं मम एतस्मिन् शिष्ये संक्रमितं भवतु चेत् ज्ञानं तत् संक्रमितं भवति। अस्माभिः विचार्यते, ओहो मम तु स्मरणे आगतम्, अद्य मम बुद्धिः बहु विकसिता आसीत्, धाराप्रवाहेण उक्तम्, एतत् सर्वं सहसा आगतं, तथा न भवति। महापुरुषाणां चिन्तनेन यदा ते चिन्तनं कुर्वन्ति, तेषां चिन्तने अस्माकं स्मरणं भवति चेदपि ज्ञानं संक्रमितं भवति। अतः अस्माकं परम्परायाम् उक्तं वर्तते यत् कश्चित् गुरुः शिष्यं स्मरति चेत् इयम् एका चिन्तनदीक्षा अस्ति। अस्माकं परम्परायाम् अस्माभिः उच्यते, ओहो गुरुभिः अस्माकं स्मरणं कृतं, गुरवः स्मरन्ति, अहोभावः भवति। अन्यपरम्परायां नास्ति, आधुनिकपरम्परायां नास्ति एतादृशः विचारः, किन्तु अस्माकं परम्परायां भवति। कदाचित् कश्चित् गुरुः वदति, यदा शिष्यः गच्छति, इदानीम् अहं तव विषये एव विचारयन् आसम्, एवं प्रकारेण यदि गुरुः वदति चेत् इदं वाक्यमपि शिष्यस्य सौभाग्याय भवति। चिन्तनदीक्षा। यथा कूर्मस्य पत्नी कूर्मी चिन्तनदीक्षया स्वपुत्रान् पालयति, पोषयति, तर्हि अत्र पुनः उक्तं विमलबोधचक्षुषः, निर्मलज्ञानपूर्णा दृष्टिः, निर्मलज्ञानपूर्णा दृष्टिः, बहु भावपूर्वकम्। एकवारम् अस्माकं तु अनुभवः वर्तते, पुनरेकवारम् अहं स्मरामि नटपुरं पूज्याः श्री नारायणस्वामिनः तत्र विराजमानः आसन्। नारायणस्वामिनः, नारायणदास महाराजाः सन्तराममन्दिरे आदिनं नेत्रे निमील्य ते उपविशन्ति स्म। बहवः भक्ताः तत्र समुपस्थिताः भवन्ति। बहुकालानन्तरं पुनः ते नेत्रे उद्घाट्य सर्वत्र पश्यन्ति। जनाः भावपूर्णया मुद्रया एवमेव स्थिताः भवन्ति। एकवारम् अस्माकम् उपरि दृष्टिः पतेत्, अस्माकं कल्याणं भवेत् इति भावनया दृष्टिं ग्रहीतुं ते उपस्थिताः, सर्वेपि भक्ताः श्रद्धालवः। पुनः ते नेत्रे निमील्य बहु दीर्घकालं यावत् एवमेव उपविशन्ति स्म। एवं च भक्ताः अपि, सर्वेषामपि भक्तानां हृदि एकः एव भावः भवति यद् अस्मासु दृष्टिः पतेत्। किमर्थं? तस्याः दृष्ट्याः वा तस्याः दृष्टेः प्रतीक्षा। किमर्थं? विमलबोधचक्षुषा, ज्ञानपूर्णा निर्मलदृष्टिः अस्ति इति कृत्वा सर्वेषामपि भावः समानः वर्तते। एकवारं गन्तव्यं भवति एतत् दृश्यं द्रष्टुं, नटपुरं गन्तव्यं भवति, नडियाद्। तत्र सन्तराममन्दिरे इयम् एका अद्भुता परम्परा वर्तते। पूज्य नारायणदासस्वामिचरणानां, नारायणदासमहाराजानां समुपस्थितौ अयम् अस्माकम् अनुभवः वर्तते। तद्वत् पूज्यानां दादाजीचरणानां, पूज्यानां डोङ्गरेजी महाराजानां, एतेषां सर्वेषामपि महानुभावानाम् अतः एव उक्तं यदेकवारं महापुरुषस्य अस्मासु दृष्टिः भवेत् चेदपि एतस्य देहस्य, एतस्य आत्मनः कल्याणं भवेत्। किमर्थं? कारणं दृष्टेः अपि एकः प्रभावः वर्तते। अग्रे उक्तं शुद्धचिद् घनमनादिवस्तु यत् ब्रह्मतत्त्वमसि भावयात्मनि। तर्हि अत्र आवश्यकता अस्ति, महत्त्वपूर्णमस्ति, भावय आत्मनि, भावं कुरु। एतादृशः भावः कर्तव्यः मनसि यद् अहं ब्रह्मणः अंशः अस्मि। तत्त्वमसि यस्य विषयस्य चर्चा क्रियते, यस्य ब्रह्मणः चर्चा क्रियते, तस्य ब्रह्मणः एव अहम् अंशः अस्मि इति आत्मनि भावय इति भगवत्पादाः वारं वारं कथयन्ति। किमर्थं? वाक्यमिदं महत्त्वपूर्णमस्ति इति कृत्वा। महापुरुषाः एकमेव वाक्यं मुहुर्मुहुर्वदन्ति, तस्य कारणं भवति तद्वाक्यं महत्त्वपूर्णमस्ति। भगवत्पादै चर्पट्पञ्जरिकायाम् एकं वाक्यं मुहुर्मुहुर् कथितं, भज गोविन्दं, भज गोविन्दं,
गोविंदं भज मूढमते इति वारत्रयम् एकस्मिन् श्लोके वारत्रयं तद्वत् कियन्तः श्लोकाः सन्ति सर्वेषु श्लोकेषु वारत्रयं वारत्रयं किमर्थं महत्वपूर्णं वाक्यमस्ति भगवद्भजनं कुरु भगवद्भजनं कुरु अत्रापि भगवत्पादाः कथयन्ति ब्रह्मतत्त्वमसि भावयात्मनि तर्हि शुद्धज्ञानचक्षुषा यः अनुभवः भवति बुद्ध्या सह अनुभवः न भवति वाण्या सह अनुभवः न भवति मनसा सह अनुभवः न भवति ज्ञानेन अनुभवः भवति भगवता श्रीकृष्णेनापि ज्ञानस्य अनुभवः कारितः अर्जुनाय अर्जुनः बोधितः अर्थात् पाठितः अर्थात् अर्जुनाय ज्ञानं प्रदत्तं कर्मणे सः प्रवृत्तः किन्तु तत्र ज्ञानम् आवश्यकमासीत् तद् ज्ञानं विमलज्ञानं कदाचित् कदाचित् दृष्ट्या अपि ज्ञानं दातुं शक्यते अस्माभिः विचार्यते मया तु रामशब्दस्य रूपाणि कदापि न स्मृतानि न रटितानि तथापि मम स्मरणे किमर्थम् अयं शब्दः अस्ति अथवा अयं शब्दः अस्मिन् लिङ्गे चलति इति तु मया पूर्वं कदापि न ज्ञातमासीत् सहसा एव मम मनसि आगतम् एवं च यदि मया अन्यस्मै पृष्टं चेत् तेनापि उक्तं भवता यद् विचार्यते तत् सत्यमस्ति अयं शब्दः एवं प्रकारेणैव चलति तर्हि प्रश्नः भवति एतद् ज्ञानं कुतः आगतम् अस्माभिः स्वयमेव श्रेयः गृह्यते इदं तु मम सौभाग्यमस्ति इदानीं ज्ञानमार्गे मम प्रवृत्तिः जाता इति कृत्वा आत्मज्ञानं जातं यदयं शब्दः अस्मिन् लिङ्गे भवति इति स्वतः एव बोधः प्राप्तः न एतादृशी क्षतिः न कर्तव्या कस्यचित् समर्थमहापुरुषस्य कस्यचित् समर्थगुरोः दृष्टिदानेन चिन्तनेन स्मरणेन इदं ज्ञानम् अस्मासु आगतं भवति अतः अत्र उक्तं यत् बुद्धिस्तु चञ्चला वर्तते यथा मनः अस्ति बुद्धिः स्थिरा नास्ति यदा बुद्धिः स्थिरा भवति तदानीं तस्य द्वे विशेषणे भवतः एकं विशेषणमस्ति ऋतुम्भरा प्रज्ञा द्वितीयं विशेषणमस्ति स्थितप्रज्ञा स्थितप्रज्ञा इति शब्दप्रयोगः क्रियते ऋतुम्भरा प्रज्ञा इति शब्दप्रयोगः क्रियते तस्य अर्थः भवति स्थिरा बुद्धिः किन्तु यदा केवलं बुद्धिशब्दस्य प्रयोगः भवति अर्थात् इदानीमपि व्यवहारस्य चिन्तनं करोति अयं बुद्धिः व्यवहारात्मिका बुद्धिः एकेह कुरुनन्दन बहुशाखायनन्ताश्च बुद्धयो व्यवसायिनाम् तर्हि बुद्धिः अर्थात् व्यवहारात्मिका बुद्धिः व्यवसायात्मिका बुद्धिः बुद्धिशब्दस्तु बहु सामान्यः अस्ति अमरकोशे बहवः शब्दाः प्रदत्ताः सन्ति बुद्ध्यै तर्हि तेषां शब्दानां ज्ञानेन अस्माकं बोधः भवति यत् बुद्धेः किमर्थम् एतावन्तः प्रकाराः निर्दिष्टाः सन्ति किमर्थम् एतावन्ति नामानि सन्ति तर्हि प्रश्नः भवति किमर्थं बुद्धिः किन्तु ऋतुम्भरा प्रज्ञा इति शब्दः अस्माभिः श्रूयते चेदपि आनन्दः आगच्छति चित्ते प्रसन्नता भवति ऋतुम्भरा प्रज्ञा स्थितप्रज्ञा स्थितप्रज्ञा स्थिता अस्ति प्रज्ञा सः स्थितप्रज्ञः श्रीमद्भगवद्गीतायां द्वितीयाध्याये परमात्मना यथा उच्यते बुद्धिर्मनीषा धिप्रज्ञा शेमुषी मतिः प्रेक्षोपलब्धिश्चित् संवित् प्रतिपद्ज्ञप्ति चेतना एतानि नामानि सन्ति अमरकोशे प्रदत्तानि सन्ति सर्वेषामपि नाम्नां भिन्नः भिन्नः अर्थः भवति अस्माभिः विचार्यते सर्वेपि पर्यायवाचिनः शब्दाः सन्ति बुद्ध्याः तथा नास्ति अवस्थाः सन्ति एवं च एका बुद्धिः तादृशी भवति यस्यां बुद्धौ केवलं तत्त्वज्ञानस्यैव क्षुधा भवति वा क्षुद् भवति तस्मिन् विषये एव तस्य चिन्तनं चलति अन्येषु विषयेषु तस्य गतिः नास्ति
किमर्थं तर्हि बुद्ध्याः कालक्रमेण तादृशः स्वभावः भवति। महापुरुषाणां संसर्गे भवति यः कोऽपि जीवः तस्य बुद्धिः पुनः तस्मिन् मार्गे एव प्रवृत्ता भवति। अतः धर्मप्रवृत्तिः कर्तव्या भवति चेदपि तत्रापि धी शब्दस्य आवश्यकता भवति। धी कारणं धार्यते इति धी, धर्मः धर्तव्यः अस्ति इति कृत्वा धी प्रज्ञा शेमुषी मति इत्यत्र धी एकः शब्दः अस्ति। धीर्विद्या सत्यमक्रोधः दशकं धर्मलक्षणम् अत्रापि वर्तते। तर्हि शुश्रूषा श्रवणं चैव ग्रहणं धारणं तथा ऊहापोहोर्थविज्ञानं तत्त्वज्ञानं च धीगुणाः। अयमपि एकः महत्त्वपूर्णः श्लोकः अस्ति। शुश्रूषा श्रवणं ग्रहणं धारणं बुद्ध्याः यदि इमाः अवस्थाः भवन्ति, बुद्धिः अनेन प्रकारेण यदि यात्रां करोति चेत् किं भवति? तर्हि अत्र उक्तं तत्त्वज्ञानं प्राप्नोति। सा बुद्धिः तत्त्वज्ञानं प्राप्नोति। तत्र सोपानानि प्रदर्शितानि सन्ति। आदौ शुश्रूषा कर्तव्या। अत्र शुश्रूषा नाम सेवा अपि कर्तव्या। यदि तत्त्वज्ञानं प्राप्तव्यमस्ति चेत् सेवा कर्तव्या, अथवा श्रवण इच्छा कर्तव्या। श्रवणेच्छा, श्रोतुम् इच्छा, शुश्रूषा। तर्हि एवं प्रकारेण शुश्रूषा क्रियते चेदपि ज्ञातुं शक्यते। तत्त्वज्ञानं शुश्रूषा केवलं श्रवणस्य इच्छया न चलति, पुनः श्रोतव्यमपि भवति। शुश्रूषा श्रवणं चैव केवलं श्रुत्वा कार्यं न भवति, ग्रहणं पश्चात् तस्माद् व्याख्यानात् अस्माभिः किं स्वीकर्तव्यं, मह्यं कः विषयः आसीत्, मम कृते गुरुणा किम् उक्तं, मम कृते अयं ग्रन्थः किं कथयति, भगवत्पादानामत्र किं वचनं, यद्वचनं मम कल्याणाय अस्ति तद् ग्रहणं। केवलं ग्रहणेन न भवति, धारणं, ग्रहणं धारणं तथा। पश्चादुक्तम् ऊहापोहोर्थविज्ञानं। पश्चात् तत्र यदि तर्कः भवति, मनसि शास्त्रार्थः भवति, यद् अत्र तु केचन संशयाः सन्ति, केचन प्रश्नाः सन्ति, किं कर्तव्यं? श्रद्धापूर्वकं श्रुतं, किन्तु श्रुत्वापि यदि प्रश्नः भवति, संशयः भवति, यथा राजा परीक्षित श्रीमद्भागवत महापुराणे श्री शुकदेव मुनिं पृच्छति, ऊहापोहर्थविज्ञानं परामर्शं कृत्वा यत्र तर्कस्य संवादस्य चर्चायाः आवश्यकता अस्ति, सर्वेपि विषयाः स्थिराः न भवन्ति एकवारं श्रुत्वा। कुत्रचित् परामर्शस्य आवश्यकता भवति चेत् पुनः परामर्शः कर्तव्यः, तर्कः कर्तव्यः, संवादः कर्तव्यः, किन्तु विनम्रभावेन। पश्चात् विज्ञानम् अर्थात् अनुभूतिः, तत्त्वज्ञानं च धीगुणाः। एते सर्वेपि धियः गुणाः सन्ति तत्त्वज्ञानाय, तत्त्वज्ञानं प्राप्तुं। किन्तु यदा तत्त्वज्ञानं प्राप्यते पश्चात् मनुष्यः शनैः शनैः मौनं प्राप्नोति। ये केचन महानुभावाः सञ्जाताः, समाजे उपदेशं दातुं बहवः महापुरुषाः सन्ति। भगवत्पादैः एतत् कार्यं कृतम्। आचार्यचरणैः श्रीमद्वल्लभाचार्येणापि उपदेशः प्रदत्तः वर्तते। सुबोधिनी टीकया श्रीमद्भागवत महापुराणस्य उपदेशः प्रदत्तः। सर्वाण्यपि शास्त्राणि सन्ति। यावत् कालपर्यन्तं शास्त्राणाम् अस्तित्वं वर्तते तावत् कालपर्यन्तं शास्त्रं नाम कस्यचित् महापुरुषस्य वाणी। किन्तु यदा शास्त्रं पूर्णं भवति अर्थात् इदानीं मया मौनं स्वीकर्तव्यमस्ति। अत्र लिखिताः श्लोकाः न सन्ति, भगवत्पादानां वाणी अस्ति इति कृत्वा अस्माभिः प्रारम्भे उच्यते। भगवत्पादानां वाणीं गातुं श्रोतुं च अयम् अवसरः अस्माभिः सम्प्राप्तः। इदमस्ति अस्माकं परमं सौभाग्यं। किन्तु यदा ग्रन्थः पूर्णः भवति वाणी अपि पूर्णा भवति, उपरता भवति, उपरामा भवति, स्थिरा भवति। एका अवस्था आगच्छति तादृशी कदाचित् अस्माकं सर्वेषामपि कदाचित् अयम् अनुभवः स्यात्। चित्तं यदा पूर्णं प्रसन्नं भवति चेदपि कदाचित् वक्तुं विवक्षा न भवति। एवं च पूर्णरीत्या यदा खिन्नं भवति चेदपि विवक्षा न भवति, वक्तुम् इच्छा न भवति। किमर्थं?
मौनस्यापि एकम् अस्तित्वम् अस्ति, मौनस्यापि एकं कार्यमस्ति, सापि एका वाणी। किन्तु यदा ग्रन्थः पूर्णः भवति तद्वत् यथा श्रीमद्भागवत महापुराणे 12 स्कन्धे श्रीशुकदेवमुनिना अन्तिम उपदेशः परीक्षिते प्रदत्तः। तस्मिन् समये पुनः शुकदेवमुनिना पृष्टं, हे राजन्, किं भूय श्रोतुमिच्छसि? तदानीं सः कथयति, इदानीं विवक्षा नास्ति, श्रोतुम् इच्छा नास्ति, वक्तुम् इच्छा नास्ति, उपरामः। यद् प्राप्तव्यमासीत् तत् प्राप्तम् इति कृत्वा इयं दशा आगच्छति। यावत् कालपर्यन्तम् असन्तोषः अस्ति, यावत् कालपर्यन्तं चित्तं ताम् अवस्थां न प्राप्नोति, यावत् कालपर्यन्तम् आत्मस्वरूपं किमिति ज्ञातुम् अवसरः न लब्धः, तावत् कालपर्यन्तमेव ग्रन्थानाम् आवश्यकता वर्तते, व्याख्यानानाम् आवश्यकता वर्तते। किन्तु एकवारं यदि तद् भवति, ब्रह्मतत्त्वमसि भावयात्मनि, तर्हि भावितम् अर्थात् कल्पितं, ज्ञातं, स्पष्टम् इदानीं पश्चात् आवश्यकता न भवति ग्रन्थस्य। इति कृत्वा भगवत्पादाः निर्वाणषटके पुनः तदपि कथयन्ति, गुरुर्नैव शिष्यः। पश्चात् गुरोः अपि आवश्यकता नास्ति, शिष्यस्यापि आवश्यकता नास्ति। यदा ब्रह्मतत्त्वस्य अनुभवः जातः, अनुभूतिर्जाता, पश्चात् आवश्यकता नास्ति, स्मरणमस्ति। एतस्य तात्पर्यं तादृशं नास्ति यद् वाराणसीं प्राप्य भगवत्पादैः कदापि स्वगुरोः गोविन्दपादाचार्यस्य स्मरणमेव न कृतम् इति न। केचन तथा वदन्ति यत् गुरुर्नैव शिष्यः, यः शङ्कराचार्येण गोविन्दपादाचार्यात् ज्ञानम् अधीतं तस्यैव गुरोः अग्रे गत्वा स्मरणं न कर्तव्यमिति उक्तं तस्मिन् स्तोत्रे। तथा नास्ति। महापुरुषाणां वाणी विलक्षणा भवति। अतः कदाचित् जटिला वाणी भवति, कदाचित् सरला वाणी भवति, वाणी क्लिष्टा अपि भवति, वाणी श्लिष्टा अपि भवति। अस्माभिः कस्याः वाण्याः प्रयोगः क्रियते, किन्तु अत्र उक्तं भगवत्पादैः सकलवाक् अगोचरम्। वाणी क्लिष्टाप्यस्ति, वाणी श्लिष्टाप्यस्ति, सरलापि अस्ति, कठिना अपि अस्ति। तर्हि अत्र न मनसः आवश्यकता, न बुद्ध्याः आवश्यकता, न वाण्याः आवश्यकता। इति कृत्वा उक्तं, यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचन। अर्थात् सूक्ष्मग्रहणशक्तिः भवति कालक्रमेण। प्रारम्भदशायां गुरुः वदति, शिष्यः शृणोति, एवमेव ज्ञानस्य विनिमयः भवति, आदानं प्रदानं भवति। किन्तु यथा यथा स्तरवृद्धिः भवति, यथा यथा क्षमतावृद्धिर्भवति, यथा यथा दशावृद्धिर्भवति, तथा तथा शब्दाः न्यूनाः भवन्ति, एवं च भावग्रहणम् अधिकं भवति। तर्हि सूक्ष्मग्रहणशक्तिः एका विकसिता भवति। पश्चात् एकेन शब्देनैव उपदेशं दातुं शक्यते। यदि एकः एव शब्दः उपदेशे उक्तः, यथा अष्टादशपुराणेषु व्यासस्य वचनद्वयं, सर्वेषामपि 18 पुराणानां सारः अर्धश्लोके आगतः। किमर्थं? सूक्ष्मग्रहणदृष्टिः, विमलबोधचक्षुषः, निर्मलं ज्ञानं, परोपकारः पुण्याय पापाय परपीडनम्। कीदृशी अस्माकं परम्परा विचारयन्तु। 18 पुराणानि सन्ति, 4 लक्षपरिमिताः श्लोकाः सन्ति, किन्तु तेषां सर्वेषामपि श्लोकानाम् अर्धश्लोकेन सारः। किमर्थम्? इदं पद्यं किमर्थम्? अयं श्लोकः किमर्थम्? तर्हि एतदेव कारणं यद् शनैः शनैः समासदृष्टिः आगच्छति, सामासिकदृष्टिः आगच्छति, सामासिकी भाषा भवति। शब्दानां प्राचुर्यं न भवति, शब्दानां बाहुल्यं न भवति, अधिकं वक्तुम् आवश्यकता न भवति। प्रथमे व्याख्याने यावद् यद् वक्तव्यमासीत् तावदेव वक्तव्यं कथनम् अन्तिमे व्याख्याने न भवति। कारणं शनैः शनैः अवस्थावृद्धिः जाता वर्तते, स्तरवृद्धिः जाता वर्तते। एका दशा निर्मिता अस्ति, भावदशा इदानीं विकसिता अस्ति,
एकेन शब्देन उच्यते चेदपि ज्ञातुं शक्यते। कदाचित् कदाचित् शब्दानामपि आवश्यकता न भवति, केवलं दृष्टिदानेन भवति। अस्माकं गृहे अतिथयः आगच्छन्ति, मध्येव किमपि काचित् सूचना देया भवति। यदि अस्माभिः उक्त्वा दीयते चेत् सर्वेपि अवगच्छन्ति यद् एवं प्रकारेण सूचना दीयते अनेन। कीदृशाः इमे गृहस्थाः? तस्मिन् समये अस्माभिः व्यवहारेपि दृष्टेः उपयोगः क्रियते, एवं च दृष्ट्या एव सङ्केतः क्रियते। अस्माकं सर्वेषामपि अनुभवः अस्ति। विमलज्ञान विमलबोधचक्षुषा निर्मलदृष्ट्या ज्ञानं यत् चक्षुर्भ्यां ज्ञानं दीयते, आमां तथा करोतु इति अनुमोदनं क्रियते। कश्चित् किमपि वदति चेत् अस्माभिः अनुमोदनं कर्तव्यं चेत् अनुमोदनाय शब्दानामेव आवश्यकता अस्ति इति न। अस्माभिः दृष्ट्या अपि अनुमोदनं कर्तुं शक्यते। एवं कुर्मः। किमर्थं? तस्यापि प्राधान्यं वर्तते। शब्दाः उपरताः। शनैः शनैः शब्दानां स्थिरता आगच्छति। शब्दाः शनैः शनैः न्यूनाः भवन्ति। उत्तरोत्तरं शब्देषु अभिवृद्धिर्न भवति, न्यूनता भवति। किमर्थं? शब्दब्रह्मणः यद् दायित्वं यत् कार्यमस्ति तत् शनैः शनैः पूर्णतां गच्छति। एवं च अस्माकं मौनमपि बहु विकसितं भवति। तेन बोधः भवति, ओ गुरोस्तु मौनं व्याख्यानं, गुरुणा अद्य किमपि न उक्तं तथापि मया अद्य सर्वं ज्ञातम्। तर्हि इयम् एका दशा वर्तते, इयम् एका अवस्था अस्ति। तर्हि अवस्थावृद्धिः भवति शनैः शनैः। यथा कस्यचित् एकस्यैव ग्रन्थस्य आश्रयः क्रियते, यदा कस्यचित् एकस्यैव महापुरुषस्य आश्रयः क्रियते चेत् क्रमेण यथा यथा अस्माभिः ज्ञानं प्राप्यते तथा तथा अवस्थावृद्धिर्भवति। एकस्य महापुरुषस्य सन्निधिः, एकस्य महापुरुषस्य सान्निध्यम्, एकस्य महापुरुषस्य संसर्गः बहुवारं क्रियते। पश्चात् शनैः शनैः तत्र शब्दाः न्यूनाः भवन्ति। सम्बन्धस्यापि तथैव वर्तते। व्यवहारे अधिकं वक्तव्यं भवति, सम्बन्धे अधिकं वक्तव्यं न भवति। अहं वदामि, पश्चात् भवान् अवगच्छति वा भवती अवगच्छति, तत् स तु व्यवहारः। किन्तु अहं किमपि न वदामि तथापि सर्वम् अवगम्यते, सः सम्बन्धः। सा एका भावदशा, सा एका अवस्था। भगवत्पादाः अत्र कथयन्ति ब्रह्मतत्त्वमसि भावयात्मनि। आत्मनि त्वया एतादृशः भावः कर्तव्यः वर्तते यद् त्वम् एव तत् ब्रह्म असि। अत्र वाण्याः आवश्यकता नास्ति, मनसः आवश्यकता नास्ति, किन्तु शुद्धचित् घनमनादि वस्तु यत् एतस्यैव आवश्यकता वर्तते। एवं प्रकारेण इदं ब्रह्मतत्त्वं त्वयि एव विराजते, अयं भावः त्वया कर्तव्यः, इदं चिन्तनं त्वया कर्तव्यम् इति अत्र भगवत्पादानां कथनं। कारणम् इदं महत्तत्त्वं, महत्तत्त्वं नाम ब्रह्मतत्त्वम्। एतस्य ब्रह्मतत्त्वस्य सत्यतत्त्वस्य सत्यब्रह्मणः चिन्तनम् अस्माकं स्वभावः भवतु, अस्माकं स्वभावः भवतु। कीटभ्रमरन्यायः तेन प्रकारेण अत्र कीटः नाम जीवः, भ्रमरः नाम ब्रह्म। तर्हि यः जीवः, जीवरूपः कीटः ब्रह्मरूपस्य भ्रमरस्य अनवरतं चिन्तनं करोति, पश्चात् सः कीटः अग्रे गत्वा भ्रमरः भवति। तद्वद् अयं जीवः अग्रे गत्वा ब्रह्म भवति, ब्रह्मविद् ब्रह्मैव भवति इति कथनस्य तात्पर्यम्। अस्तु, कालः सञ्जातः इति कृत्वा अयं विषयः अत्रैव अस्माभिः पूर्णः क्रियते। एतस्य विषयस्य अग्रेपि चर्चा तु वर्तते, किन्तु एतस्य श्लोकस्य अत्र चर्चा पूर्णा भवति। अद्यापि भवद्भिः अयं जनः शान्त्या धैर्येण श्रुतः, तदर्थं भवतां सर्वेषां धन्यवादः। द्वाभ्यां श्लोकाभ्यां सत्रमिदम् अस्माभिः भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयात् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद्विश्वस्य मङ्गलं। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ